தனிகை இல்லாத என்னோடு தனிமையை கண்டு. अस्य श्रीमहालक्ष्मीसहस्रनामस्तोत्रमहामन्त्रस्य श्रीमहाविष्णुर्भगवान् ऋषिः, अनुष्टुप् छन्दः, महालक्ष्मीः देवता, श्रीं बीजं, ह्रीं शक्तिः, ह्रैं कीलकं। मम सर्वपीडापरिहारार्थं, सर्वदुःखदुरितदारिद्र्यविनाशार्थं, सर्वाभीष्टसिद्ध्यर्थं च श्रीमहालक्ष्मीप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम्। पद्मानने पद्मकरे सर्वलोकैकपूजिते, सान्निध्यं कुरु मे चित्ते विष्णुवक्षस्थलस्थिते। भगवद्दक्षिणे पार्श्वे श्रियं देवीम् अवस्थिताम्, ईश्वरीं सर्वभूतानां जननीं सर्वदेहिनां, चारुस्मितां चारुदधिं चारुनेत्राननभ्रुवम्, शुकपोलां सुकर्णाग्रन्यस्तमौक्तिककुण्डलाम्, सुकेशां चारुबिम्बोष्टिं रक्ततुङ्गघनस्तनीम्, अलकाग्रैरलिनिभै।